श्रीमदाञ्जनेय भुजंग प्रयात स्तोत्र मनोजवं मारुततुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमतस्मरणात् भवेत्। ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मण प्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं। रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ राम प्रियोगः। सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः। निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः। रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव। जराभारतो भूरिपीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत प्रभो मे दयालो।
महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियोगः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः
रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियोगः
सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरिपीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे
कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ राम प्रियोगः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरिपीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं
भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ राम प्रियोगः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरिपीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं
भजे लक्ष्मण प्राणरक्षाति दक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ राम प्रियोगः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति प्रपन्नानुरागं
प्रभाकाञ्चनाभं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं त्रिणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादा द्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ राम प्रियोगः सुधासिन्धुमुल्लङ्घ्य नाथोग्रदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीता तिशोकापहारी समुद्रां तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्गः रमानाथ रामः शमानाथ रामः अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणा रूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं
नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिंगलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजंग प्रयातं प्रभाते प्रदोषेऽपि वा चार्धरात्रेऽप्यमर्त्यः पठन्नस्नतोऽपि प्रमुक्ताघजालं सदा सर्वदा रामभक्तिं प्रयाति।